प्रणम्यन्ते स्वामी चरण। Noroe. श्री गुरु पिघलवार। Noroe. ॐ स्फटिकरजतवर्णम् औप्तिकीमक्षमालाम् अमृतकलशविद्यां ज्ञानमुद्रां कराग्रे दधतमुरगकक्षं चन्द्रचूडं त्रिनेत्रं विदितविविधभूषं दक्षिणामूर्तिमीडे गणेशपटुकस्तुता रतिसहायकामान्विता स्मरारिवरविश्चरा कुसुमबाणबाणैर्युता अनङ्गकुसुमादिभिः परिवृता च सिद्धैः स्त्रिभिः कदम्बवनमध्यगा त्रिपुरसुन्दरि पातु नः पौर्णमासी शशधर इव यः प्रस्फुरन्निस्तरङ्गं चिद्व्योमस्फारनाद रुचिविसरलसद्बिन्दुवक्त्रोर्विमालम् अत्यस्पन्दस्वरूपी प्रथयति सकृतोङ्कारशुण्डक्रियादृक् दन्त्यास्यूयं हठात्वः शमयतु दुरितं शक्तिजन्मा गणेशः। प्रणम्यन्ते स्वामी चरण। नारायण। Non clear. शिवमणि त्रिपाठी जी सन्ति जी स्वामी चरण। गृहे सन्ति क्वचित् अन्यत्र वा? अच्छा, क्वचित् अध्ययने व्यापृता वा? नहीं वो स्वामी चरण अत्र छात्रावासे अस्मि स्वामी चरण। अनुपपत्त्यधिकरणम् अनुपपत्ति अधिकरणम् अद्य अस्माभिः विचार्यते। यावतः आचार्यवर्याः सम्प्राप्तः। वेदावता इह सामान्येन जीवस्य उपास्यत्वं नास्ति, किन्तु उपासकत्वम् इति निरूपितम्। तत्र जीवस्य अहङ्ग्रहोपासनायाम् अपि उपासना भवति कस्य? कार्यब्रह्मणः। उपास्यत्वं कार्यब्रह्मणः एव भवति। उपासकत्वं भवति जीवस्य। तो जीवब्रह्मणः तत् केवलम् अहङ्ग्रहोपासनायाम् अपि तत्र अहङ्ग्रहे सति अहङ्ग्रहः तर्ह्येव भवति यतो हि भेदः। जीवस्य उपास्यत्वम् उपासकत्वं ब्रह्मणः परमेश्वरस्य वा उपास्यत्वम् इति। तो उपास्य उपासकयोः केचित्सु सूत्रेषु रामचन्द्रमहाभागा एवम् आचार्य। साध्य ऋषिः भवति। साध्यनारायण ऋषिः सिद्धनारायण ऋषिः देवता, साध्यनारायण ऋषिः हते ऋषिः देवता, साध्यनारायण ऋषिः देवता, सिद्धनारायण ऋषिः देवता, साध्यनारायण ऋषिः साध्यनारायणः ऋषिः। तो तत्र उपास्य उपासकयोः साध्य उपासकयोः एव साध्य साधनत्व इति कल्पना भवति। यत्र नादेवो देवमर्चयेत
यद्वाहङ्ग्रोपासनायां तज्ज आत्मन्येवात्मानमनुपश्येत इत्यादि अत्र उपासकत्वं जीवस्य एतेषां मते अपि जीवस्य उपासकत्वं वर्तते। एवं शान्त्यधिकरणे जीवस्य उपासकत्वं केचित्सु जीवस्य उपासकत्वं तत्र उत्क्रम्यंशमादाय उत्क्रमिष्यद्देवं भावात् इति औडुलोमि इति उक्ते जीवस्य उपासकत्वं वर्तते। उपासकत्वं तु ब्रह्मण एव। पुनरपि सकलजीवसमष्टि हिरण्यगर्भोपादानभूतस्य नारायणस्यापि विश्वादिकब्रह्मविषयत्वम् उपासकत्वम्। तो बहुतनाम जीवस्य उपासकत्वं किन्तु तत्र नारायणस्य भगवतः उपास्यत्वं तत्र सिद्ध्यति। नारायणः उपास्यः। तो अत्र उच्यते श्रीकण्ठाचार्येण नारायणस्य अभिविश्वादिकब्रह्मविषयकम् उपासकत्वं नोपास्यत्वम्। तत्र नारायण इति उक्ते नारायण इति पदेन येभ्यः ब्रह्म एव गृह्यते, परब्रह्म न। एवं परब्रह्म तु परमेश्वरं शिवं साम्बम् एव, साम्बं परमेश्वरम् एव परब्रह्म इति पदेन। हरिस्ते साहस्रं कमलबलिमादाय भावयोर्नेकोने तस्मिन् निदमुरहन्नेत् कमलं ततो भक्तिद्रेक परिणतमष्टचक्रवंशः त्रयाणां रक्षायै त्रिपुरहरिजागृति। नोपास्यत्वम् इति अविधातुम् इदमधिकरणम् आरभ्यते। अनुपपस्ते तु न शारीरः। अस्य महोपनिषदे श्रूयते विषयः पतिं विश्वस्यात्मेश्वरगुं शाश्वतं शिवमच्युतं नारायणं महाज्ञेयम्। ऋग्परिशिष्टे नारायणसूक्तं वर्तते। नारायणीयं महानारायणीयं वर्तते। तत्रैवं महोपनिषदि अपि वर्तते। ऋग्परिशिष्टे तत्र केवलं महानारायणीयम् एव वर्तते। महोपनिषद् इत्यस्मिन् अस्मिन्नपि नारायणीयम् अन्तर्भूतम्। पतिं विश्वस्यात्मेश्वरं शाश्वतं शिवमच्युतं नारायणं महाज्ञेयं विश्वात्मानं परायणम्। तत्र विश्वात्मानम् इति उक्त्या भगवतः सार्वात्म्यं यावत्तु प्रतिपादितं, नारायणस्य शिवत्वमपि प्रतिपादितं, शिवत्वमपि प्रतिपादितम्। अत्र विश्वपतित्वादिलक्षणयुक्ततया नारायणशब्दवाच्यो मूर्त्यात्मा परमेश्वरो वा इति सन्देहः। नारायणीपदेन नारायणः यथा तदैव तत्र प्रोक्तं प्रपञ्चसारमते तु नारायण एव। कारणार्णवे त्रिदेवेभ्यः यः भगवान् स्तूयते, यः भगवान् अभ्यर्थितः स तु भवति नारायणः। कस्मिंश्चित् क्षीरसागरे नागपर्यन्ते शयानः नारायणः। किन्तु अस्य मते विवरणकार अस्य त्रिविक्रमदीपिकाकारमते साधकस्य शुद्ध अंतःकरणम् एव नारायणः। तत्र अंतःकरणनवच्छिन्न अंतःकरणसम्भिन्नबोधत्वेन भगवतः अंतःकरण असम्भिन्नस्य भगवतः नारायणस्य यद्रूपं स्फुरति तद्भवति स्वाभ्यन्तरे भगवता। यतो हि त्रिदेवाः स्वयं नारायणम् आरिराधिषन्ति, अत एव एभ्यः परतरः सर्वेश्वरः चतुर्थः भवति यत्र भगवान्। अत्र विश्वपतित्वादिलक्षणयुक्ततया नारायणशब्दवाच्यो मूर्त्यात्मा परमेश्वरो अन्यः वा इति सन्देहः। तत्र मूर्तपक्षे सहस्रशीर्षं देवम् इत्यारभ्य सहस्रशीर्षत्वादिविधेयत्वेन नारायणस्य मूर्त्यात्मन एव उद्देश्यत्वेन अभ्यासात्। तो श्रीकण्ठाचार्यमते नारायण इति पदे महानारायणीये यन्नारायणं पदम् आवृत्तं तत् मूर्तं भवति और तस्य उपोद्बलकत्वेन तत्र पुरुषसूक्तस्य प्रथमा ऋचा उदाहर्यते सहस्रशीर्षम्। न ये सहस्रशीर्षम् इति तु महानारायणीयस्यैव प्रथमः मन्त्रः। सहस्रशीर्षं देवं विश्वाक्षं विश्वतोमुखं विश्वं नारायणं देवं तद्विश्वं पुजीवति। तत्र सहस्रशीर्षं मुद्गलोपनिषद रीत्या सहस्रशीर्षं सहस्रशब्दः संख्यावाचकः नास्ति, अनन्तवाचकः। अतैव सहस्रशीर्षम् इति पदेन आनन्द्यं सूच्यते।
नो चेत् यदि सहस्रशीर्षं देवं विश्वाक्षं विश्वतोमुखम् इत्युक्ते तत्र सर्वत्र व्यापकत्वम् एव तत्र सिद्ध्यति, अमूर्तत्वम् एव तावत् सिद्ध्यति। किन्तु अत्र नारायणशब्दवाचो मूर्त्यात्मा परमेश्वरो अन्यो वा मूर्त्यात्मन एव उद्देश्यत्वेन अभ्यासात्। तो सहस्रशीर्षत्वादिविवेक्षया मूर्तत्वमेव भवति। समुद्रेन्तं विश्वशम्भवम् इति समुद्रशायित्वादिलिङ्गात् च तत्र समुद्रेन्तं विश्वशम्भवं विश्वं नारायणं देवं पतिं विश्वस्यात् पतिं विश्वस्यात्मेश्वरम्। तो तत्र समुद्रशायित्वादिलिङ्गात् समुद्रशायी समुद्रश्चत्र अच्छा प्रपंच का प्रपंचसारे और अस्माकं किं वर्तते त्रयोक्रमदीपिकाकारमपि तु प्रपञ्चः समुद्रः क्षीरसागरः क्वचित् बाह्यं नास्ति, शुद्धान्तःकरणम् एव क्षीरसागरः। तत्र धवल शुद्ध विशुद्ध तद् विशुद्धसत्त्वप्रधानत्वात् क्षीरादीनां सत्त्वगुणप्रधानस्य श्वेतवर्णादिविपेक्षया समुद्रशायित्वात् लिङ्गात् च समुद्रशायित्वादिलिङ्गात् तत्र समुद्रे कश्चित् अमूर्तः वा निरवयवः वा समुद्रे स्थातुं न शक्नोति, समुद्रे न भवति। फणासहस्रनचितरजिते नागपर्यङ्कभूषिते यः शेते योगमास्थाय तस्मै निद्रात्मने नमः। यः शेते योगमास्थाय तस्मै तत्सर्वं मूर्तविषयमेव। तात्पर्यवाचकं तत्तात्पर्य तत्पर्यायवाचक अच्युत हरिशब्दादिप्रयोगाच्च नारायण एव मूर्तात्मा। नारायणस्यत्र मूर्तात्मा नाम सगुणत्वं सगुणत्वं चतुर्भुजा ये किं मण्डुक्तमालङ्कृत सर्वगात्रं नारायणं केशवमप्युपैमि। ये वर्तते महाभारते लिखितं किरीटकेयूरमहार्ह निष्कैदमण्युत्तमालङ्कृत सर्वगात्रं नारायणं केशवमप्युपैमि। तादृशं केशवं नारायणं स तु मूर्त एव भवितुमर्हति। इति समुद्रशायित्वादिलिङ्गाच्च तात्पर्यवाचक अच्युतशब्दी हरिशब्दादिप्रयोगाच्च नारायण एव मूर्तात्मा नारायण एव मूर्तात्मा विश्वपतित्वादिना लिङ्गेन प्रतिपाद्यत इति पूर्वः पक्षः। सिद्धान्तः नारायणात्मा महेश्वर इति नारायणात्मा महेश्वरः ये सिद्धान्तितम्। अत्रापि पाशुपतानां मतेपि यद्यपि पाशुपतानां पाशुपतानाम् उपासनाक्रमे शिवः भूत्वा यजेत् विष्णुम् इति वर्तते। शिवः भूत्वा यजेत् विष्णुं विष्णुर्भूत्वा यजेत् शिवम्। शिवस्य हृदये विष्णुः विष्णोः हृदये शिवः। तो अनेन नारायणात्मा महेश्वरः नारायणस्य आत्मा महेश्वरः और तद्विपरीतेन महेश्वरस्य आत्मा अपि नारायण इति सिद्धान्तितम्। तत्कथं प्राप्यते विश्वपतित्वादिना परमेश्वर धर्माणां तदर्थान्तरे नारायणे अनुपपत्तिः। विश्वपतित्वम् अत्र पशुपतित्वमेव विश्वस्य विश्वस्मिन् ये पशवः सन्ति पाशबद्धाः मलसम्पृक्ताः येषां पतित्वं तु पशुपतेरेव प्रसिद्धं। तो तत् पतिं विश्वस्यात्मेश्वरं शाश्वतं शिवमच्युतं तत्र शिवपदम् अपि आगच्छति। तो अत एव एवं प्राप्यते यत् अस्य सूक्तस्य महातात्पर्यपर्यालोचने शिवस्य हृदये शिवात्मा नारायणः और नारायणस्य आत्मा शिवः उभयो अन्योन्यात् स्कन्दोपनिषदि वर्तते। विष्णोस्तु हृदये शिवस्य हृदये विष्णुः विष्णोस्तु हृदये शिवः। तदर्थान्तरे नारायणे अनुपपत्तेः। ततो विश्वपतित्वादिकं नारायणे अनुपपत्ते नारायणे न उपपन्नं तत् शिव एव भवति। अतः मूलसूक्ते वर्तते पतिं विश्वस्यात्मेश्वरं शाश्वतं शिवम् अच्युतं। शिवमपि लिखितम् अच्युतमपि लिखितम् एकले नारायणे अर्थात यः नागपर्यङ्कभूषिते या शेषशायी भगवान् विष्णुः तस्य विश्वपतित्वं न भवति। विश्वाधारत्वं वरं स्यात् विश्वपतित्वं न भवति।
पशूनां पतये वृक्षाणां पतये जनानां जगदां पतये इति तैत्तिरीय इस संहितायां आरण्यके वा इत्यादिना परमेश्वरे एव निखिलभुवनाधिपत्यम् अभ्यस्यते परमेश्वरस्य एव निखिलभुवनाधिपत्यम् अभ्यस्यते एको हि रुद्रो न द्वितीयाय तस्थुः य इमान् लोकान् ईशते ईशता ईशनीभिः तो रुद्र व्यतिरिक्तस्य जगदीश्वरत्वं निषिध्यते विश्वादिको रुद्रो महर्षिः विश्वादिकत्वं च तस्यैव श्रूयते अतो विश्वपतित्वादिलक्षणो नारायणात्मा परमेश्वर इति समीचीनं ननु नारायणात्मा इति नारायणान्तर्यामी परमेश्वर इति हृदयं तद् अयुक्तम् नारायण परं ब्रह्म इत्यादि नारायणस्य परब्रह्म भावं मुक्त्वा पद्मकोशप्रतीकाशम् इत्यादिना पुरुषस्य हृदयपुण्डरीकस्थानं मुक्त्वा तस्य मध्ये वह्निशिखा इत्यादि जीवरूपं मुक्त्वा शंकरा शंका अच्छा जी शंकर नारायण मूर्ति तत्र शंकर अर्ध हरिहरात्मका मूर्ति तत् मन्ये तत्र उभयोः ऐक्यमपेक्षया तन्न भवति तत्र तु कस्मिंश्चित् अवतारविशेषे उभयोः शंकरनारायण इति मोहिनी अवतारविषये उभयोः यत् हरिहरात्मिका मूर्तिः आराध्यते अत्र तु परमेश्वरस्य कः कस्य अभ्यन्तरे विष्णोः नारायण विष्णोः शिवस्य आत्मत्वेन और विष्णोः शिवस्य आत्मत्वेन निरूपणं क्रियते रुद्राध्यायेऽपि येषु येषु मन्त्रेषु प्रार्थना दृश्यते तदगतप्रार्थनीयविशेषणानां स्थावकत्वकल्पनेऽपि नान्यत्र तत्कल्पनावकाशः अच्छा इत्यादिना पशूनां पतिः पशूनां पतये नमः इति रुद्र्यां मन्त्रः गच्छति तस्यापि परमेश्वर एव निखिलभुवनाधिपत्यम् अभ्यस्यते तत्र अस्य श्रीकण्ठाचार्यमते यत् नारायणस्य निखिलभुवनात्मकत्वं न सिद्ध्यति स ब्रह्मा स शिवः स हरिः स इन्द्रः सोऽक्षरः परमस्वराडिति इति विप्पित् इति तद्विभूतित्वं ब्रह्मशिवादीनाम् उच्यते अतो नारायण एव विश्वपतिः परं ब्रह्म भूतो जीवान्तर्यामित्वेन उपास्य इति तदात्मकत्वेन तदुपास्यं च परमेश्वरस्य वक्तुं युक्तम् नारायण विश्वपतिः परब्रह्मभूतो जीवान्तर्यामित्वेन उपास्य नारायणः सर्वगतः और परब्रह्मभूतः जीवान्तर्यामित्वेन उपास्यः और नारायणस्य आत्मकत्वेन तदधिकत्वं यद्यस्य आत्मा भवति स तस्मात् सूक्ष्मः व्यापकश्च भवति जो शरीरे जीवः भवति तज्जीवः शरीरम् अपेक्षया अधिकं भवति एवमेव जीवैः जीवचैतन्य ईश्वरः जीवचैतन्यरूपेण प्रविष्टः स जीवम् अपेक्षया अधिकं भवति एवं तदात्मकत्वेन तदधिकत्वं च तदुपास्यत्वं च परमेश्वरस्य वक्तुं युक्तम् इत्यतः आह कर्मकर्तृव्यपदेशात् च तत्र कर्मत्वं कर्तृत्वं व्यवदिश्यते तत्र ध्यातृध्येययोगयोः परमेश्वरनारायणोः तत्कथं कर्मकर्तृव्यपदेशः अत्र अनेन परमेश्वरस्य नारायणस्य आत्मत्वेन निरूपणं क्रियते कर्मकर्तृव्यपदेशात् च अस्मिन् तु विश्वपतित्वं पतित्वं परमेश्वरस्यैव भवति नारायणस्य भवति परब्रह्मात्मकत्वं ब्रह्मात्मकत्वं वा और नारायणस्य भी आत्मभूतस्य परमेश्वरस्य तदो आधिक्यम् एव सिद्ध्यते अनुपपत्तिस्तु न शारीरः शरीरम् अस्य
इति शारीरः आत्मा। तो अत्र शिवार्गमणिदीपिकाकारः लिखति यथा शाण्डिल्यविद्यायां जीवसामान्यस्य प्रसङ्गो नोपास्यत्वेन किन्तु उपासकत्वे। शाण्डिल्यविद्यायां तत्र अयं अणीयान् श्यामाकाश्च जायाकरी अत्र शाण्डिल्यविद्यास्मिन् अपि वर्तते। नीवारशूकवत्तन्वी पीता भास्वत्यरूपमा तस्याः शिखाया मध्ये परमात्मा व्यवस्थिता। नीवारशूकवत्तन्वी आत्मनः अणीयत्वं पुरस्कृत्य अणीयत्वमपि महीयत्वमपि वर्तते। तत् ईयसुन् प्रत्ययस्य महीयान् अणीयान् ईयसुन् इत्यस्य कः अभिप्रायः इति पुरा अस्माभिः अधीतम्। शाण्डिल्यविद्यायां जीवसामान्यस्य प्रसङ्गो नोपास्यत्वेन किन्तु उपासकत्वेन तथैव चैतन्यमध्ये सर्वोत्कृष्टस्य नारायणस्य नारायणानुवाक्योपसङ्गोऽपि दृष्टान्तसङ्गतिं दर्शयन् उत्तराधिकरणम् अवतारयति। इह तु अनुपपत्तिस्तु शिवमणि पठितुं शक्यते न सन्ति। तैत्तिरीयोपनिषदि जी स्वामी ध्वनि स्पष्टं न आयात्। जी दः पठ्यताम्। विश्वपतित्वा अनन्येश्वरत्वादिधर्मैः प्रतिपाद्यः पञ्चकृत्याधिकारिषु मूर्त्यात्मसु अष्टमूर्त्यधिकरणे मूर्त्यात्मसु पंचसु अच्छा पंचकृत्य मूर्त्यात्मसु पंचसु पंचमी नारायणाख्यो मूर्त्यात्मा अतः मूर्त्यात्मातीतः परमेश्वरः इति तयोर्मध्ये कस्य विश्वपतित्वादिकम् इति कथ्यते। ग्रन्थः नास्ति किम्? अस्ति स्वामीचरणः। एकं शैथिल्यं वर्तते, स्वास्थ्यम् अनुकूलं वर्तते न वा? जी जी अस्ति स्वामीचरणः। अत्र स्वामीचरणः पृष्ठसङ्ख्या PDF मध्ये 26,300 पृष्ठः। जी स्वामीचरणः। मूर्त्यात्मसु पंचसु पंचमो नारायणाख्यो मूर्त्यात्मा उत मूर्त्यात्मा अतीतः परमेश्वर इति तयोर्मध्ये कस्य विश्वपतित्वादिकं युक्तम् इति अनवधारणात् संशयम् आह महोपनिषदि इत्यादिना। इत एव प्रचलति स्वामीचरणः। आम्, संशयो द्रष्टव्यः इत्येव। जी यद्यपि नारायणः तत्र विश्वपतित्वादिधर्मैः प्रतिपाद्य इति स्पष्टमेव, तथापि नारायणः स्वकीयैः तैः प्रतिपाद्यः उत परमेश्वराभेददृष्ट्यवलम्बनैः तदीयैः इति संशयो अर्थो द्रष्टव्यः। अत्र एवं पूर्वपक्षः श्रुतिरेव भगवती विश्वपतित्वादिधर्मेषु प्रमाणम्। श्रुतिश्च पतिं विश्वस्य इत्यादि इत्यादि विश्वस्यात् पतिं विश्वेश्वरात्मपतिं विश्वेश्वरं शाश्वतमच्युतं पतिं विश्वस्यात्मेश्वरं शाश्वतमच्युतम् एवं महानारायणीये वर्तते। पतिं विश्वस्य इत्यादि श्रुतिः इत्यादिना नारायणस्य तान् प्रतिपादयति विश्वपतित्वम्। यद्रे अत्र हि नारायणम् उद्दिश्य विश्वपतित्वादयो अभिधीयन्ते। इतीयानाम् एनावृत्तं स्वं च दिवं महिं च इत्यादि इव प्रथमार्थत्वात् तत्त्वं नारायणः परः व्याप्य नारायणः स्थितः इत्यादि प्रथमान्तसामानाधिकरण्यात्। न च प्रथमानामेव भूयः सृष्ट्वा पतयः कथेत इत्यादौ इव द्वितीयार्थत्वं कल्प्यताम् इति वाच्यं। प्रथमान्तत्वे विना एव क्रियाध्याहारम् उद्देश्य
भावेन अन्वयोपपत्तिः। द्वितीयान्तत्वे उपासीत इति क्रियाध्याहार प्रसंगात्। यद्यपि रुद्राध्याये रुद्रस्यापि विश्वपतित्वादिकं श्रुतं तथापि तस्य न नमस्कारैः इष्टानिष्टप्राप्तिनिवृत्तिप्रार्थनालिङ्गैः स्तुतिपरत्वावसायात्। स्तुतिपरवाक्येभ्यः स्तुतिपरवाक्येभ्यः तत्त्वपरवाक्यस्य वाक्यस्य प्रबलत्वात् तदनुसारेण विश्वपतित्वादिकं नारायणस्य असाधारणधर्म इति व्युपगन्तव्यम्। नारायण नारायण अनुवाकस्यन्यपरत्वं शङ्कितुं शक्यं यतो हि नामतः एव नारायण अनुवाकः। तत्र शिवस्य परमेश्वरस्य विश्वपतित्वं कश्चित् किमर्थम् अस्य तत्र नियुञ्जीत। नारायणवाक्ये लिखितं पतिं विश्वस्यात्मेश्वरं शाश्वतम् अच्युतं पतिं विश्वस्यात्मेश्वरं शाश्वतं शिवमच्युतं। तो तत्र नारायणस्यैव नारायणसूक्तत्वात् अविधानस्यैव तत्र शब्दगत्या एव नारायणस्य विश्वपतित्वं सूच्यते। ये पूर्वपक्षः वर्तते। नारायणनामाभ्यासेन नामाभ्यासेन अच्युतानन्तहरिनामनिर्देशेन समुद्रशायित्वलिङ्गेन च अवगमितश्च तत्परत्वस्य अविचलत्वात्। तस्माद् देवान्तरेषु विश्वपतित्वादिश्रवणं परिच्छिन्नकतिपयैश्वर्यादिपरतया योजनीयम्। अत एव लोकाक्षिगृह्ये कृच्छ्राङ्गहोममन्त्रे मन्त्रेषु अग्नये पृथिव्याधिपतये स्वाहा इत्यारभ्य ब्रह्मणे लोकाधिपतये स्वाहा इत्यन्तैः एकादशभिः मंत्रैः अग्नि सोम वायु सूर्येन्द्र यम वरुण कुबेर महासेन सेन रुद्र ब्रह्मणां पृथ्वी नक्षत्र ऋक्षद्युः सुरप्रेत सलिलक्षय सेन भूतलोकेषु एकैकस्मिन् अधिपत्यम् उक्त्वा विष्णवे सर्वाधिपतये स्वाहा इति मंत्रेण नारायणस्य सर्वाधिपत्यम् उक्तम्। सूत्रे जी नहीं लोकाक्षी गृह्य सूत्रे। अच्छा लौगाक्षिकय्यसूत्रं तु येषां कठशाखीयानां भवति कृष्णयजुर्वेदस्य। अत्र वैषम्यं भवति कृष्णयजुर्वेदत्वात्। ये नारायणीयं यद्वा अस्यापि कृष्णयजुर्वेदे अन्तर्भावः क्रियते कैश्चित् महानारायणीयम् इत्यस्य। महानारायणोपनिषत् इति नाम्ना याज्ञिकोपनिषत् महानारायणीयं ऋग्परिशिष्टे महानारायणीयम् इति नामधेयः स्तुतं। सहस्रशीर्षं देवं विश्वाक्षं विश्वशम्भुवम् इत्यादि तस्य तु ऋग्वेदात्मकत्वं पौरुषात्मकत्वं वर्तते। तो तत्र लौगाक्षीरीत्या अच्छे उदाहरणं दीयते। लौगाक्षिगृह्यसूत्रे कृच्छ्राङ्गहोममन्त्रे अपि अग्नये अधिपतये स्वाहा इत्यारभ्य ब्रह्मणे लोकाधिपतये स्वाहा इति अन्तरैः एकादशभिः मन्त्रैः अग्नि सोम वायु सूर्य इन्द्र यम वरुण कुबेर महासेन रुद्र ब्रह्मणां पृथिवी नक्षत्र इत्यादीनाम् आधिपत्यम् उक्त्वा विष्णवे सर्वाधिपतये स्वाहा इति मन्त्रेण नारायणस्य सर्वाधिपत्यम् उक्तम्। अत एव तत्र लौगाक्षिगृह्यसूत्रवचनात् तस्मादिह नारायण एव विश्वपतित्वादिधर्मैः निर्दिश्यत। अत्र सिद्धान्तः, अत्र अयं सिद्धान्तः। लौगाक्षिगृह्यसूत्राणि तत्र श्रुत्यादिवत् प्रमाणीक्रियन्ते न वा? ब्राह्मणारण्यकग्रन्थानां गृह्यसूत्राणां तत्र कर्मरहस्यप्रतिपादकत्वात् मन्त्ररहस्यप्रतिपादकत्वात् गृह्यसूत्र श्रौतसूत्राणां तत्तत् कस्मिंश्चित् तत्र प्रसङ्गविशेषे होमविशेषे कस्मिंश्चित् देवतायां किं कीदृशी बुद्धिः करणीयं तत्
अनेनैव भवति तत् दृष्टान्तत्वेन तत्र सर्वत्र न प्रयोक्तुं शक्यन्ते। तो अत्र सिद्धान्तः नारायणस्य नारायणस्य आत्मभूतः परमेश्वर एव विष्णुपतित्वादि धर्मशाली न तो मूर्त्यात्मा नारायणः। अत्र विश्वपतित्वं वत्यस्य मीमांसा क्रियते। तो यद्यपि लोगाक्षिब्रह्यसूत्रे कृष्णाङ्गहोम मध्ये तत्र सर्वेषां मुक्तानां पृथ्वी नक्षत्र अंतरिक्षादि सुरप्रेत शरीर यक्षसेना इत्यादीनां विष्णोः सर्वाधिपत्यं मुक्तम्। तो ते अत्र ये एकादश ये देवताः अत्र उल्लिखिताः तेषां तु सर्वलोकात्मकत्वं विश्वात्मकत्वं सर्वात्मकत्वं न भवति। यतोहि येषाम् आधिपत्येन विष्णोः सार्वात्म्यं विश्वाधिपत्यं स्यात्। अत एव अयं सिद्धान्तः नारायणस्य आत्मभूतः परमेश्वर एव पठ्यताम्। परमेश्वर एव विश्वपतित्वादि धर्मशाली न तो मूर्त्यात्मा नारायणः। स तु तदभेदभावनाभ्यासदार्ढ्येन तदभेदम् आपन्नः तद्धर्मे व्यपदिश्यते न स्वकीयैः। तत्र विश्वपतित्वादि अनुपपत्तेः रुद्राध्याये हि परमेश्वरस्य प्रपञ्चान्तर्गतैक वस्त्वाधिपति वस्त्वाधिपत्य प्रदर्शनेन सर्वाधिपत्यं स्थिरीक्रियते। तस्य न तावन् नमस्कारयोगेन दौर्बल्यं तद्योगे हि नमस्कार्य महिमसमर्पकाणां विशेषणानाम् अर्थविवक्षाम् एव उपोद्बलयति नत्वर्थविवक्षां पारयति। नमस्कृत्य हि वसीयान् समुपचरन्ति इति श्रुतौ सर्वं रुद्र इति वै प्राहुर्मुनयः तत्त्वदर्शिनः नमस्कारेण सहितं गौरवात् परमेश्वरेण वसीयांसं किं वसीयान् वर्षीयांसं वा वर्षीयान् वसीयः वसीयांसम् उपचरन्ति। ये कस्मिंश्चित् भिन्न ये कृष्णयजुर्वेदस्य रुद्राध्यायं मन्त्रः भविष्यति। तत्र वसीयान् इति मन्त्रं वर्तते। इति पाठवेदः वर्तते। नमस्कारेण सहितं गौरवात् परमेष्ठिनः ते अग्रे सर्व वै रुद्र इत्यादि मंत्र तात्पर्य कथनार्थ लैंग पुराण वचने च नमस्कारस्य विषयोत्कर्ष प्रयुक्तत्व प्रतिपादनात् नमस्कार्योत्कर्ष गवेषणे श्रुति विशेषण समर्पितोत्कर्ष महा उत्कर्षम् अपहाय उत्कर्षांतर परिग्रह योगात्। तथा च रुद्राध्याय गतेन अनितर साधारणेन नमस्कार भूयस्त्वेन नमस्कार्यस्य सर्वोत्कर्ष सिद्ध्य नमस्कार घटित तत्तन्मंत्रगत नमस्कार्य विशेषण समर्पित सर्वाधिपत्यादि रूप एव सिद्ध्यति। प्रार्थनायाः स्तुतिलिंगेन दौर्बल्यं भवदपि यत्र मंत्रे सादृश्यते तत्रैव भवेत् नान्यत्रापि। अन्यथा पुरुष सूक्तैक वाक्यता पन्नोत्तर नारायणावसानगतेन प्रार्थनालिंगेन सूक्तद्वयस्यापि स्तुतिपरत्वं प्रसज्यते। जी। तस्मात् रुद्राध्यायेऽपि येषु मंत्रेषु प्रार्थना दृश्यते तद्गत प्रार्थनीय विशेषणानां तावत्
तावकत्वकल्पनेऽपि नान्यत्र तत्कल्पनावकाशः। तथापि नारायणम् उद्दिश्य विश्वपतित्वादिविधानैः ऐदं पर्येण प्रवृत्तं वाक्यं नमस्कारपरवाक्येभ्यः तादर्थ्येन विश्वपतित्वादिसमर्पकेभ्यः प्रबलम् इति चेन् न पतिं विश्वस्य इत्यादेः अपि विधानैः इदं पर्यासिद्धेः। ऐदं पर्या इदं पर्या इदं परः इदं परत्वं पतिं विश्वस्यात्मेश्वरगुं शाश्वतं शिवम् अच्युतम् अत्र अस्मिन् वाक्येऽपि ऐदं पर्यः विद्यते। तत्र नमस्कार परवाक्येभ्यः किञ्चित् तत्र दौर्बल्यं भवति प्रतिपादने। यतोहि नमस्क्रिया भवति उत्कृष्टत्वापकृष्टत्व उत्कर्षापकर्ष तारतम्यः तत्र णु भावः भवति, तत्र किञ्चित् उत्प्रेक्षा वर्तते। नमस्कारपूर्वकं यत् नमस्कार्ये नम्ये नम्यनन्तरभेदे नम्ये किञ्चित् यत् उत्कर्षः नम्यस्य यत् उत्कर्षः प्रतिपाद्यते तत् तल्लिङ्गं न भवति जी। तो अनेन त्रिलिङ्गदौर्बल्यं भावितं, किन्तु क्रियान्वये सम्भवति द्वितीय तत्र पतिं विश्वस्यात् इत्यादिरपि तद्विधान ऐदं पर्या सिद्धे तद्विधान ऐदं पर्यः अर्थात ऐदं पर्य विश्वात्मत्व इत्यादि ये परत्वम नारायणम उद्देश्य विश्वपतित्वम और ऐदं पर्यत्वम अनेन न सिद्ध्यति। नमस्कार परवाक्येभ्यः स्पष्टं भवति नो भवति। जी स्वामित्रिणः किञ्चित् भवति। द्वितीयान्तानां तद्विश्वम् उपजीवति अत्र विश्वम् इति द्वितीयान्तम्। विश्वपतित्व इति वाक्ये प्रथमा इव विभक्तिः वर्तते। तद् विश्वम् उपजीवति इति श्रुतकर्म क्रियात् अन्वये सम्भवति द्वितीयार्थग्रहणा योगात्। विश्वम् इति अन्यथापि विश्वं भवति और विश्वम् इति द्वितीयान्तं विश्वम् इत्यस्य द्वितीयान्तम् अपि विश्वमेव भवति न। विश्वं पश्यत्येकनीडं तत्र विश्वं भवति द्वितीयान्तम्। विश्वम् इति अन्यत्र विश्वम् इति नपुंसकान्तम्। अतएव तद् विश्वम् उपजीवति श्रुतिकर्मक्रियान्वये सम्भवति द्वितीयार्थ प्रहाणा योगात्। द्वितीयार्थ प्रहाणं द्वितीयार्थस्य निरसनं तत्र न भवति। अतएव अनन्तमव्ययं कविगं समुद्रयन्तं विश्वशम्भवं तत्र अव्ययं कविं समुद्रयन्तं विश्वशम्भवं तदन्तविधिः द्वितीया विभक्तिः अत्र वर्तते। यस्य येन अर्थसम्बन्धः इति न्यायेन प्रथमान्तपदेभ्यः प्राचीनया क्रियाया अन्वयो उपपत्तेः प्रथमान्तानां भिन्नवाक्यत्वोपपत्तेः सर्वत्र प्रथमार्थकल्पने बहुधा वाक्यभेदाश्रयणीयत्वात् द्वितीयान्तेषु तदर्थ अत्यागे प्रथमान्तपदघटितमन्त्रयोरेव तदाश्रयेण लाघवात्। श्रवणम् जी अत्र एको हि रुद्रः न द्वितीयाय तस्थुः यः भी द्वितीयाय नाम द्वितीयाय चतुर्थी वर्तते। ये विभक्ति व्यत्ययः अपि भवति वेदे। द्वितीयाय तस्थुः अत्र विभक्ति व्यत्ययः भवति यद्वाच विभक्ति व्यत्ययेन एको हि रुद्रः न द्वितीयाय तस्थुः तत्र रुद्रस्य द्वितीयत्वव्यावर्तनाय द्वितीयाय सद्वितीयत्वव्यावर्तनाय शिवव्यतिरिक्तस्य जगदीश्वरत्वं निषिध्यते। तस्य हि अयम् अर्थः एक एव रुद्रः न तत्र द्वितीयस्तिष्ठति। किं सर्वात्मना निषिध्यते न। स इमान् लोकान् ईशनीभिर्शक्तिभिरीष्टेत्। शिवस्य एव ईश्वरत्वात् यद्वा विश्वपतित्वं भवति विश्वस्य तत्र पतित्वं यद्वा तत्र किं प्रोक्तमासीत्
नियमनधारणाभ्यां धारणात्वात् नियमनात्व एव ईश्वरत्वं भवति। तद् जगदीश्वरत्वं सर्वात्मना निषिध्यते। तन्न सर्वात्मना किं सर्वात्मना निषिध्यते ईश्वरस्य परमेश्वरस्य जगदीश्वरत्वं यद्वा स इमान् तन्न निषिध्यते। यतो हि इमान् लोकान् ईशनीभिर्शक्तिभिः इष्टे तादृग्द्वितीयो निषिध्यत। द्विताश्वतर एव यो देवानाम् इति यो देवानां प्रथमो बभूव रुद्रो महर्षि इति अस्मिन् मन्त्रे अस्य विश्वाधिकत्वं च श्रूयते। विश्वपतित्वं विश्वाधिकत्वे सत्येव सिद्ध्यति। वैदिके यदन्तर्यामितया अन्तर्यामि ब्राह्मणे यः पृथिव्यामन्तरे सञ्चन् इत्यादिषु अन्तः प्रविश्य नियमयति तेन तेस्य विश्वपरिमितित्वं विश्वपरिच्छिन्नत्वं न भवति। विश्वाधिकत्वे सति एव विश्वस्य नियामकत्वं यद्वा यामकत्वं भवति। एवं यहापि विश्वाधिकत्वे सति एव विश्वस्य ईश्वरत्वं पतित्वं सिद्ध्यति। तद् विष्णुपतित्वलिङ्गम्। तदन्यस्य विश्वपतित्वे तस्य तदिकत्वा सिद्ध्यति। यथा हिरण्यगर्भः हिरण्यगर्भे जीवविशेषः भवति यद्वा तत्र कश्चित् देवताविशेषः भवति यद्वा परमेश्वरः भवति तत्र परमेश्वर एव भवति अभेदात्। हिरण्यगर्भः सूर्यमण्डलान्तर्वर्ती हिरण्मयः पुरुषः वस्तुतः परब्रह्म परमेश्वर एव भवति। यतो हि परमेश्वरेण तस्य अभेदः। अभेदोपेक्षया परमेश्वरत्वम् एव तद्भवति। अत एव अभेदात् सूर्यमण्डलान्तर्वर्ती पुरुषे कश्चित् जीवविशेषबुद्धिः क्रियते चेत् ते तस्यापि आपाततः परमेश्वरे एव तत्र परमेश्वर एव तस्य परमेश्वरे पर्यवसीयते। एवं यहापि यदि विष्णु इत्यादीनां सार्वात्म्यं सार्वभौमत्वं भवति और शिवस्य नारायणस्य आत्मत्वात् नारायणस्य हृदयत्वात् तत् रुद्रस्य नारायणस्य अपि विश्वपतित्वं तत्र भञ्जा भवति। किं भवति कुलालस्य तत्र कुलाल यथा अधमर्ण्यत्वादिवत् प्रतिभुवः अधिमर्ण्यत्वादिवत् अधिमर्ण्यवत् अधमर्ण्यत्वं भवति नोमिनी इत्यस्य यः ऋणं दापयति तो तस्यापि ऋणित्वं भवति। किन्तु मुख्यऋणित्वं भवति कस्य यः ऋणम् आयच्छति। यः तस्य किं करोति रिकमेण्ड् करोति ऋणाय नोमिनी इति नामधेयः तस्यापि अधमर्ण्यत्वं भवति। तो एवमेव तद्वदेव एतेषाम् विश्वपतित्वं या त्रिदेवानां जगज्जन्मादिहेतुत्वं तत्र एवमेव भवति स्वातन्त्र्येण नहि। अग्रे पठ्यताम्। पतिं पतीनां परमं परस्ताद् यदामदेवं भुवनेशमीड्यं न तस्य कश्चित् पतिरस्ति लोके न चेशिता नैव च तस्य लिङ्गम्। तकारणं कारणाधिपाधिपो न चास्य कश्चित् जनिता न चाधिपः। प्रीताश्वतर्वचोभिः अस्यार्थः स्पष्टं सरलं वर्तते। इत्यादिकं शब्दतो अर्थतश्च प्रत्यायकं किमपि तत् प्रापकं प्रमाणम् इति ततो निर्विवाद विश्वाधिकत्वसिद्धिः अनुसन्धेया। अन्यदापि युक्त्या अपि विश्वात्मकत्वं विश्वपतित्वं विश्वाधिकत्वे सति एव भवति। न हि कस्यचित् न्यूनत्वे कस्मात् चित् न्यूनत्वे सति अपि तस्य पतित्वं भवति। यदि विश्वाधिकः रुद्रो विश्वाधिपः विश्वाधिकः इति विश्वापतित्वे तदधिकत्वं न सिद्ध्यति इति पूर्वपक्षः। किन्तु अत्र विश्वपतित्वं तस्यैव सिद्ध्यति यः विश्वाधिकः स्यात्। विश्वोत्तीर्ण विश्वाधिकत्वं नाम विश्वोत्तीर्णत्वम्। सकारणं
कारणाधिपाधिपो न चास्य कश्चिद्गणिता न चाधिपः इत्यादिकं स इति पदेन परमेश्वरः अत्र परमेश्वरम् अभिप्रयन् ये सकारः इति उच्यते। अनुसन्धेय ननु अग्निर्वै देवानाम् अवगमो विष्णुः परमः तदन्तरेण सर्वा अन्या देवता इति बहुरिच ब्राह्मणे विष्णोः सर्वदेवतोत्कर्ष श्रूयत इति चेत् मैवम् तत्र शङ्का भवति अग्निर्वै देवानाम् अवमः अवमः ये अस्मिन् अवरक्षणे धातुः वर्तते रामसलैमावाग जी संपदा जी बस दर्शाएंगे देवानाम् अवमः अवमः संपदा की न्यूना इत्या संपदा अवमः न्यूनत्वे अवमः विष्णुः परम देव अग्निर्व ननु अग्निर्वै देवानाम् उसवा संपदा रक्त कोई भूतो रक्त का इत्य भूतो मरि संपदा अवमः गीत अपकृष्ट और पालन यूने अर्थे जी देवानाम् अवमः विष्णुः परमः तत्र परमः प्रतियोगित्वेन अवमः इति लिखितं तदन्तरेण सर्वा अग्न्या देवता इति बहुरिच ब्राह्मणे विष्णोः सर्वदेवोत्कर्ष श्रूयते तत्र विष्णुम् अग्निम् अपेक्ष्य विष्णोरुत्कृष्टत्वम् अस्मिन् मन्त्रे प्रतिपादितम् इति चेत् मैवम् अग्ना वैष्णवपुरोडाशार्थपादस्यस्य अग्निर्मुखं प्रथमो देवतानाम् अग्निरेतु प्रथमो देवतानाम् अग्निः सर्वा देवता अग्निमुखा वै देवताः देवाः राजानौ वा एतो देवतानां यदग्नि सोमौ इति स्तुतिवे यथाग्निदेवता देवतानां स्यात् ऋतूनां कुसुमाकरः द्विपदां ब्राह्मणश्रेष्ठ इत्यादि श्रुतिभिः हुताशनपुरोगमाः इत्यादि विष्णुपुराणादिलिङ्गैश्च अग्नेः उत्कर्षप्रतीतेः सर्वदेवतान्यूनत्वायोगेन अग्निरवम इति अंशे कांश्चित् देवताविशेषान् प्रति अग्नेः अवमत्वपरतया संकुचितार्थत्वस्य सदावलम्बनार्थत्वाद् अर्थवादरूपस्य वक्तव्यतया तत् समभिव्याहृते विष्णुः परम इत्यंशेऽपि तथा तस्य उचितत्वात् अत्र अवमः इति अर्थः भिन्ने अर्थे वर्तते यत्तु इमम् अर्थवादम् अवलम्ब्य ग्रहणार्थं च पूर्वमिष्टेः तदर्थत्वात् इति पूर्वतन्त्राधिकरणे तस्योचितत्वात् च ग्रहणार्थं पूर्वतन्त्राधिकरणे सिद्धान्तवर्णनं तदविवक्षितार्थं कश्चिद् अर्थवादम् अवलम्ब्य प्रवृत्ति पूर्वपक्षे तथा भूतमेव अर्थवादान्तरम् अवलम्ब्य तन्निराकरणार्थं महृदयवाचा महृदया एव प्रतिवाचो भवन्ति इति न्यायेन प्रवृत्तं क्वचित् कृत्वा चिन्तारूपम् इति तत्रैव अधिकरणे वक्तव्यम् ग्रहणार्थं च पूर्वम् इष्टेः तदर्थत्वात् अत्र पूर्वतन्त्राधिकरणं अस्मिन्नेव पूर्वतन्त्राधिकरणे तद्वक्तव्यम् एतेन विश्वस्माद् इन्द्र उत्तरः न किरीन्द्रत्वाद् उत्तरः इत्यादि मन्त्रेषु इन्द्रादीनां विश्वोत्तरत्वं दृश्यत इत्यभिशङ्का निरस्ता तत्र उत्तरत्वं विश्वस्य उत्तरत्वे विश्वोत्तरत्वम् अत्र न भवति विश्वस्माद् इन्द्र उत्तरः तत्र किरीन्द्रः तदुत्तरः इत्यादि मन्त्रेषु इन्द्रादीनां विश्वोत्तरत्वं न किरीन्द्र तदुत्तर इत्यादि मन्त्रेषु इन्द्रादीनामपि विश्वोत्तरत्वं दृश्यत इत्यभिशङ्का निरस्ता कर्मविधिः तावद् अर्थवादवत् अर्थवादवत् कर्मान्वयी पदार्थस्मृत्यानां मन्त्राणामपि अन्यपरत्वाविशेषेण अनन्यपरवेदान्तप्रतिपन्नार्थविरुद्धार्थ समर्पणाक्षमत्वात् कर्मान्वयी पदार्थेषु असमर्थानां अत एव अनूहनीयानां तद्विशेषणानां मन्त्रेषु बहुलम् उपलब्धेश्च अनेनैव अवमः तेभ्यः उत्तरः इत्यादिभ्यः एव
एतेषां विश्वोत्तीर्णत्वं यद्वा विश्वोत्तरत्वं विश्वस्मादिन्द्र उत्तरः इत्युक्ते सति इति मन्त्रेभ्यः इन्द्रस्य विश्वोत्तरत्वं तावत् न सिद्ध्यति। तत्र अर्धवादः अनूहनीयानां तद्विशेषणानां मन्त्रेषु बहुलम् उपलब्धेश्च तत्र व्यत्ययः अपि भवति। इयमेव सा या प्रथमा व्यौच्छद इत्यादौ इष्टकासु परमेश्वरीयधर्मारूपेण स्तुतिवदिन्द्रे परमेश्वरधर्मारूपेण स्तुतिसम्भवात् च। तो तत्र इयमेव सा या प्रथमा व्यौच्छद इत्र इष्टकासु इष्टकानाम् एव उत्तरत्व अनुत्तरत्व वा अत्र अभिप्रेतम् इति इत्यपि प्रसङ्गः अत्र सम्भवति। इयमेव सा या प्रथमा व्यौच्छद इत्यादि इष्टकासु परमेश्वरीयधर्मारूपणेन स्तुतिवदिन्द्रे परमेश्वरधर्मारूपणेन स्तुतिसम्भवात्। स्तुत्यादौ यद् विश्वाद् विश्वोत्तरत्वं यत् प्रोक्तं तत् तत् तन्न भवति, तत् तस्य धर्मः न भवति। अपि चाथर्वशिखायां ध्येयनिर्धारणार्थे ध्यायति ईशानम् इत्यादि सन्दर्भे स्वाभाविकनिरतिशय ऐश्वर्यवान् अत एव सकलफला फलप्रदानशक्तिः शिवो शक्तः शिवो मुमुक्षुभिर्ध्येय इति प्रतिज्ञाय ब्रह्मादयः किं न तादृशा येन ते तैर्ध्येयाः न स्युः इत्याकाङ्क्षायां तेषां शिवाद् उत्पत्तिवर्णनेन ते परिचिन्नैश्वर्या इति सूचयित्वा शिवोऽपि कुतश्चित् उत्पन्नात् उत्पन्नश्चेत् सोऽपि तथा स्यात् इति शङ्कापरिहारार्थं तस्योत्पत्तिभावं प्रतिपाद्य सोपपत्तिकम् अनितरसाधारणं तस्य सर्वैश्वर्यम् उपसंहृतम्। व अथर्वशिखायाम् अथर्वशिखोपनिषत् इत्यस्मिन् मुमुक्षुभिः सकल फलप्रदान शक्तः शिवः मुमुक्षुभिर्ध्येय तत्र सकलफलप्रदान इत्यस्मिन् मोक्षफलस्यपि दातृत्वं शिवस्य भङ्ग्या सूच्यते। तत्र ब्रह्मादयः किं न तादृशा तेभ्यः सकलफलदातृत्व तेषां सकलफलदातृत्वे का शङ्का। तो सकलफलदातृत्वं तत्र शिवाद् उत्पत्तिवर्णनेन ब्रह्मणः शिवस्य उत्पत्तिवर्णनं शिवस्य ब्रह्मादयः किं न तादृशा तत् परिच्छिन्नैश्वर्या इति सूचयित्वा शिवोऽपि कुतश्चिदुत्पन्नः तत्र ब्रह्मणः तत्र देवानामपि सङ्कुचितैश्वर्यत्वात् तेषां शिवस्यैव तत् सकलफलदातृत्वं न तु ब्रह्मणः इत्यादीनां यद्वा ब्रह्मणः सर्वात्मकत्वात् सर्वाधिकत्वात् शिवस्य ब्रह्मादीनां त्रिदेवानां द्वारेण शिवस्यैव सकलफलदातृत्वे सति तत् शिवस्यैव तस्य परमेश्वरस्य आधिक्यम् एव तावत् सिद्ध्यति इति चेत् तत् शङ्कानिरसनाय अत्र पुनः तत्र शङ्का भवति शिवोऽपि कुतश्चित् उत्पन्नश्चेत् सोऽपि स तथा स्यात्। शतध्वनीय ब्राह्मणे ब्रह्मणः ललाटात् रुद्रस्य उत्पत्ति इति प्रसिद्धम्। ब्रह्मादिभ्यः उत्पन्नत्वात् शिवस्यापि सङ्कुचितैश्वर्यत्वं कथं न स्यात्। तत्शङ्कापरिहारार्थं तस्योत्पत्त्यभावं प्रतिपाद्यते। न तस्य किमो जनितासि कश्चित् न तस्य जातः न तस्य जनितासि कश्चित् तत्र रुद्रस्य कश्चित् शिवस् परमेश्वरस्य कश्चित् कश्चित् उत्पादकः नास्ति। तस्य उत्पत्त्यभावं प्रतिपाद्य सोपपत्तिकम् अनितरसाधारणं तस्य सर्वैश्वर्यम् उपसंहृतम्। ऐश्वर्यं भवति किन्तु द्विप्रकार संकुचित ऐश्वर्यं भवति निरतिशय ऐश्वर्यं भवति। निरतिशय ऐश्वर्यं तु तत्र संकुचित ऐश्वर्यं नाम तत्र किं भवति एतेषां तत्तत् व्यापारपरिमितत्वात् तावदैक ऐश्वर्यं भवति। मुमुक्षुभिर्ध्येय इति प्रतिज्ञादयः ब्रह्मादयः किं न तादृशाः येन ते तैर्ध्येयाः न स्युः इत्याकाङ्क्षायाम् उच्यते। तस्य सर्वैश्वर्यं भवति परमेश्वरस्य इतरेषां सङ्कुचित ऐश्वर्यम्।
तदेतत् सर्वं मत्ता अत्ताचराचरग्रहणात् तदेतत् सर्वम् अत्ताचराचरग्रहणात् इति अनन्तराधिकरणे स्फुटीकरिष्यते ततश्च ब्रह्मादीनां ध्येयत्वग्रे वक्षति अग्रिमं ध्येयत्वव्यवच्छेदाय ऐश्वर्यपरिच्छेदाद परिच्छेदाद उपम उद्भाव्य परिच्छेद दोषम उद्भाव्य परिच्छेद दोषम उद्भाव्य परिच्छेद दोषम उद्भाव्य ध्येयत्वेन उपदिष्टस्य शिवस्य तद्दोष परिजिहीर्षया निरतिश ऐश्वर्य प्रतिपादनं संकुचित ऐश्वर्य परत्वे अन्यत्र उद्भावित दोष परिहारा अलाभेन संकोचा सहिष्णुत्वात् सर्वलोकगत्या आकाश शांत आकाश अनंतत्व प्रतिपादनवत अन्यथा सिद्धम। क्यों जी गोवी भट्ट जी ये प्रणम्यन्ते स्वामीकरण उदाहरितम् अन्यत् च देवतान्तरैश्वर्य प्रतिपादनं चातुर्मास्य फले अक्षय्यत्वम् अक्षय्यत्वविपदेशवत् देवतान्तरैश्वर्य प्रतिपादनं तत्र चातुर्मास्य फले क्षयिष्णुनि अन्य उपासनायाः फलं क्षयिष्णु चातुर्मास्य अक्षय्यं वै चातुर्मास्य याजिनां सुकृतं भवति याजिनः सुकृतं भवति तत्र इतर देवता अन्य देवतान्त ऐश्वर्य प्रतिपादनम् येषाम् ऐश्वर्यम् अपि च चातुर्मास्य फलस्य अक्षय्यत्वं प्रतिपादितम् तद्वत् संकुचितार्थपरं नेतुं शक्यम् अन्यथा सिद्धम् संकुचितार्थपरात्र संकुचित यथा क्षयिष्णुफलत्वम् अक्षय्यं फलम् इत्यादिवत् तत्रापि निर्दिशय ऐश्वर्यं संकुचित ऐश्वर्यम् इति इत्यनयोर्भेदः ऊहितुं शक्यते। ब्रह्मादयोऽपि लोकानां सर्गस्थित्यन्तहेतवः विग्रहानुग्रहं प्राप्ता शिवस्य वशवर्तिना शिवः पुनर्न कस्यापि निग्रहानुग्रहात् निग्रहास्पदम् अतो अनतिशय ऐश्वर्यं तस्यैवेति सुनिश्चितम् इति आह अतर्क्य ऐश्वर्ये त्वयि अनवसर दुस्तो हतधियः किं वर्तते रामचंद्र शर्मा जी कुतर्कोऽयं काश्चिन् मुखनिर् अतर्क्यं नाम असंकुचित निरतिशय ऐश्वर्यम् एव अतर्क्य ऐश्वर्यम् सत्यवाचार्य अतर्केश्वर्ये त्वयि अनवसर दुस्थो हतधियः तत्र येषां ये अन्यत्र शिव व्यतिरिक्तानां असंकुचित ऐश्वर्य निर्दिश ऐश्वर्य इति प्रतिपादयताम् एव तत्र भवति कुण्ठिताः तेषां बुद्धिः कुण्ठिता अतर्क्यैश्वर्ये त्वयि अनवसर दुस्थो तत्र अतर्क्यैश्वर्ये असंकुचित ऐश्वर्ये बुद्धिप्रवेशः नास्ति तत्र बोधगम्यः भवितुं न शक्यते यद्बोधगम्यः तर्हि तस्य अतर्क्यैश्वर्यं नास्ति निर्दिशय ऐश्वर्यत्वं नास्ति तो एवमेव येषां दुरवस्थितिः वर्तते तर्केणापि न भवति युक्त्यापि न सिद्ध्यति उदाहरणानि तु नैव सन्ति अतएव अतर्क्यैश्वर्ये त्वयि अनवसर दुस्थो हतधियः कुतर्कोऽयं काश्चित् मुखरयति मोहाय जगताम् केवलं येषां यत् केवलं तत्र भवति संसारं जगतां मोहाय कुतर्कः अयं कुतर्कः प्रसृतः नारायणं परमचैतु जातये न चैवं भूतं नारायणस्य विषपतित्वादिवर्णनं लोकाक्षगृह्यका विष्णवेश्वरपतये की मंत्रो न पूर्वमंत्र प्रतिपन्नेभ्यो अग्न्यादिदेवेभ्यः विवच्छिद्य नारायणे सर्वैश्वर्य प्रतिपादकम् तत्र नारायणस्य संकुचितैश्वर्यत्वम् अत्र न निवार्यते विष्णवे सर्वाधिपतय इति एकं कृच्छ्राङ्गहोमे विश्राङ्गहोम प्रसंगे नारायणस्य सर्वैश्वर्यत्वं
अन्येषाम् एकादश दशाधिक देवतानाम् ऐश्वर्यम् अपेक्ष न्यूनातिरेक इति तारतम्येन न भवति। नारायणस्य विश्वपतित्वं तत्र भवति शिवस्य नारायणस्यपि आत्मत्वात् शिवस्य विश्वपतित्वात् एव नारायणस्यापि विश्वपतित्वं भवति। लोकाक्षिगह्याम्ना तो विष्णवे सर्वाधिपतये इति मन्त्रो न पूर्वमन्त्रप्रतिपन्नेभ्यः आदिदेवीभ्यः विवच्छिद्य नारायणस्य सर्वैश्वर्य प्रतिपादकः। द्वादश होमेषु प्रत्येकम् ये 12 होमाः सन्ति कृच्छ्राङ्गहोमे प्रत्येकं विनियुक्तानां मन्त्राणाम् एकवाक्यत्वाभावात् प्रत्येकं चतुर्यन्तानाम् अग्न्यादिपदानां शिखावाक्यान्तर्गतपदानामिव कैभ्यश्चित् सर्वैश्वर्य विवच्छेदे क्वचित् तत्प्रतिपादने च सामर्थ्याभावात्। तत्र रुद्राय भूताधिपतये स्वाहा इति मन्त्राप्नातो रुद्रो लोकपालः। यस्य यत्र विष्णोः येषां सर्वाधिपतित्वं यदुक्तं तत्र रुद्रस्य रुद्रम् अपेक्षपि रुद्राय भूताधिपतये स्वाहा इति यत् उक्तम् अवमः इति अवमः तत्र वर्तते। तो रुद्रादीनाम् अवमत्वं भवति लोकपालत्वात् इन्द्रादिप्राय पाठात्। इन्द्रस्यापि भूताधिपतित्वं स्वाहा भूताधिपतित्वं लोकपालत्वं 10 दिक्पाला एव लोकपालाः। अतः लोकपालत्व व्यपेक्षया विश्वपतित्वं न तो सार्वात्म्य न तो सर्वैश्वर्य असंकुचित ऐश्वर्यत्व व्यपेक्षया एवं उक्तम्। अच्छा अस्य अग्रे श्वः विचारयिष्यामः। भवि जी स्वामी शरण। अस्य किञ्चित् चतुर्गणचन्द्रिकायाः ये षडध्वमण्डलम् अधिगतं किं षडध्वमण्डलं किं भवति? जी स्वामी शरण। ये षडध्वानाम् अभिधानानि कंठस्थं क्रियन्ते वर्णात्व पदात्व भुवनात्व पदात्वः कलात्वः भुवनात्वः पदात्वः मन्त्रात्वः वर्णात्वः तत्सर्वम् आहत्य षडध्वानि भवन्ति। शक्तिरूपे स्वाभिन्नतया अवस्थितं स्थितिकाले च बहिःसृष्टौ समुपलभ्यता इति उक्तं पूर्वस्मिन् पक्षे। षडध्वप्रपञ्चं इदानीं शक्तिः स्थितौ त्वयि वर्तते इति विगतश्लोके लिखितम्। इदानीं शक्तिसम्बन्ध अद्वयविमर्शेन तत्र द्विप्रकारावस्थितिराधाराधेयत्वभावः भवति भेदपूर्वकम् अभेदपूर्वकं वा। शैवागमेषु शिम्बीकोशन्यायः वर्तते। शिम्बी नाम ये सेम् इत्यस्य फलं भवति तस्मिन् बीजानां तत्र अवस्थितिर्भवति पङ्क्तौ एकस्मिन् पङ्क्तौ और सर्वेषाम् एव शिम्बी इत्यस्मिन् समावेशः भवति। तो एवं षडध्वमण्डलं शक्तितत्त्वे शक्तिस्वरूपे स्थितः भेदपूर्वकं तत्र भेदः वर्तते। शिम्बी इत्यस्य शिम्बी और शिम्बी फलानां भेदः वर्तते। मयूराण्डन्यासन्याये तु मयूराण्डे तत्र मयूरस्य शिखा पिच्छ और शिखा पिच्छ उच्छादि अवयवानां तत्र केवलं एकरसतया तत्र अवस्थितिर्भवति। तो तद्भवति अभेदभावनया। तो सतर्धमण्डलं शक्तिस्वरूपे भेदेन स्थितः अभेदपूर्वकं वा स्थितः बहिः समुपलभ्यत इत्युक्तं पूर्वस्मिन् पक्षे। इदानीं शक्तिसम्बन्धाद्वयविमर्शेन समुपासिता शक्तिर्योगिजनैः निरन्तरं स्वात्माभिन्नतया भाव्यते। अत्र योगिजनैः शक्तिः स्वात्माभिन्नतया भावयति। लौहित्यमित्येतस्य सर्वस्य विमर्शः। लौहित्यं भवति विमर्शशक्तिः। विमर्शशक्तिः स्वात्माभेदेन तत्र अस्माभिः पूर्वमपि उक्तं ये श्रीविद्योपासकैः श्वः भूते उत्थाय अहं देवी न चान्योस्मि ब्रह्मैवाहं न शोकभाक् इति प्रातस्मरणं क्रियते। प्रातःकाले स्मर्यते।
योगी जनैः निरन्तरं स्वात्मा भिन्नतया विभाव्यते आवयोरन्तरं देवी नश्यतु आज्ञाबलात् तव स्वात्मा भेदेन विभाव्यते योगिनोऽपि षडद्धमण्डलं हृदिनिधाय तो या शक्ति स्वात्मा भेदेन योगी भी विभाव्यते तस्याः अभ्यन्तरे सा शक्ति षडद्धमण्डलादि प्रपंचेन प्रपंचम स्वस्मिन् निगृहीता स्वस्मिन् अंतर तस्याम् अंतर्भाविता अंतर्भूता योगिनोऽपि षडद्व निधाय निरावृत तद्रूप स्वेच्छया तो यत् सर्वं यत् किं यत्किमपि देशतः कालतः वा संकोच हेतु तत्सर्वं प्रपंचेऽन्तर्भूतं तो तत्र निरावृत चिद्रूपा तस्य अनावृत रूपत्वात् निरोधोऽस्ति करेचित् स्वेच्छया बाह्याभ्यन्तर रूपेण स्फुरति क्वचित् तु योगी वयः स्वेच्छया यथा योगिनः स्वेच्छया कायव्यूह चित्तनिर्माणादि विधौ योगिनः अन्तर्मुखतया स्थिता बहिः स्थूले जगति स्वयोगबलेन यत्किमपि सृष्टुं शक्नुवन्ति एवमेव तत्र बहिरपि स्थिताः और अभ्यन्तरे सति अपि बहिरेव बहिः स्फुरति स्वाभिन्न समावेश भावनया ध्यायन्तः स्तुष्यन्ति सन्तुष्यन्ति इति विमर्शपर्याय इच्छाशक्तिर्माहात्म्यावभासनं कुर्वन् शक्तिवैभवं भङ्गिभेदेन इदं करोति पठितम् अस्माभिः योगिभिः को आराध्यते मणिमन्त्र विग्रह इत्यादि स्थाने स्वच्छन्दतन्त्रे षडद्धा तत्र दिव्याः कुलपूजने कुलार्चने पीठः किं न पीठानि कति सन्ति शक्तिशरीरे गुरुशरीरे स्वात्मशरीरे स्वकलशे स्वशिरः उत्तमाङ्गे यद्वा तद् विग्रहे देवता विग्रहे वेद्यां मण्डले त्रिशूलादौ पद्मत्रिशूलादौ तत्र भवति मण्डपं सकृदेव्याः आराधनं योगिभिः क्व क्रियते अन्तराहितषडत्वमण्डलैः षडध्वप्रपञ्चम् आत्मसात् कृत्वा तस्मिन् तमेव षडध्वप्रपञ्चं मण्डपत्वेन भावयित्वा तत्र भवति यागमण्डपम् तस्मिन् यागमण्डपे विमर्शरूपेण प्रत्यवमर्श सातत्यरूपेण योगिभिः ध्यायते तो इदानीं योगिभिः तत्र ये शाम्भवोपायम् आश्रिताः योगिनः षडध्वातीतं स्वात्मानं सततं विमृशन्ति ते भवन्ति उत्तमाधिकारिणः अन्येषां कृते ये उपायमात्रम् आश्रित्य उपायः किम् अत्र आद्यन्तकोटिनिभालनादय इहोपायाः आद्यन्तकोटिनिभालनं किम् आदिः भवति मूलम् और अन्तकोटिः भवति द्वादशान्तम् मूलतः प्रवृत्ति पठ्यतां मूलतः प्रवृत्तिपावकाश्रयम् मूलतः प्रवृत्तिपावकाश्रयं द्वादशान्तनिधनं शिवे जगत् द्वादशान्तनिधनं शिवे जगत् बाहतत्प्रथनयोर्निषेदुषि तत्प्रथनयोर्निषेदुषि मज्जयस्व तव धाम निचित्पदे मच्चयस्व तव धाम्नि चित्पदे तव चित्पदे धामनि वाह तत्प्रथनयोः निषेदुषि वाह तत्प्रथनः वाह भवति स्थितिः तस्य विकासादि यत् विश्वप्रपञ्चस्य मूलतः प्रवृत्ति पावकाश्रयः पावकाश्रयम् अत्र द्वादशान्त इति अर्थः कृतं द्वादशान्ते यः जगत् निधनं भवति द्वादशान्ते तेषाञ्चित् मते सप्तदशान्ते स्वकलाग्रे लीयते सचराचरं तत्र द्वादशान्ते जगतः यत्र द्वादशपर्यन्तं तत्र निधनं भवति निधनं नाम अत्र जगतः विलापनं द्वादशान्ते तदनन्तरं सप्तदशान्ते त्रुटिपातानन्तरं तत्र जगतः निधनं भवति प्रविलापनं भवति तदनन्तरं वाह प्रथनयो वाह तत्प्रथनो वाह भवति ये वाहच्छेदः वाह चित्त प्राणस्य वाह तस्य प्रथनः तस्य विस्तरः तयोः तस्य अन्तराले यावस्थिता तस्मिन् चित्पदे तव चित्पदे मज्जयस्व मां निमज्जय अर्थात् चित्शक्तिरेव अत्र आराध्यते यत् मां निजपदे चित्पदे मां मज्जयस्व
तत्र यत्नं तु न चलति, शक्तिपातेनैव तत्र चित्पदे निमज्जनं भवति। स्वयं तत्पादुका मज्जनं परिपूर्णं ध्यानं भावनोपनिषद इत्यस्य प्रयोगे लिखन्ति किं नाम पदुपादाचार्यः। स्वयं तत्पादुका निमज्जनं परिपूर्णं ध्यानं। तो ये स्वयं तत्कर्तुं न शक्यते, कः कुत्र निमंशति। अतएव भगवती विवेकव्यक्त्यवच्छिन्न चैतन्यात्मिका भगवती यत्र आराध्यते मां मज्जयस्व। मूलाधारात् द्वादशान्तं यावत् चक्राणां द्वादशकं कथं? प्रथमः मूलः, द्वितीयः स्कन्दः, तृतीया नाभि, चतुर्थः हृदयं, पंचमः कंठः, षष्ठः तालुः, सप्तमः भ्रूमध्य, अष्टमः ललाटः, अष्टमः तत्र नवमः भवति सहस्रार, यद्वा नवमः भवति नादः, बिन्दु नादः, नादान्तः, शक्तिः, व्यापिनी, समन उन्मना पर्यन्तं भवति द्वादशम्। चक्राणां द्वादशकं जन्माग्र मूल नाभिकन्द हृद कंठतालु मध्य ललाट ब्रह्मशक्ति व्यापिनी। तत्र ब्रह्मरन्ध्र उपरि शक्तिः व्यापिनी, तत्र उन्मनी समनी इत्यधिकं वर्तते। षण्ढस्वरान् चतुरः वर्जयित्वा, इत्यादि षण्ढान् वर्जयित्वा षोडश चतुर्दश स्वराः, द्वादश वा स्वराः अवशिष्यन्ते। तो मूलम् आरभ्य चतुर्दश स्वरात्मिका यद्वा द्वादश स्वरात्मिका भगवती द्वादशान्तः संकलय्य द्वादश स्वराः कुत्रचित् प्रोक्त द्वादश चक्रेषु ध्यातव्या इति उपदिष्टम्। तदैवं भविष्यति अस्य योजना प्रयोग समये जननाग्रे वा मूले आकारः, इकारः कंधे, ईकारः नाभौ, उकारः हृदये, ऊकारः कंठे, एकारः तालु, ऐकारः भ्रूमध्ये, ओकारः ललाटे, औकारः ब्रह्मरन्ध्रे, अम्कारः शक्तिः, अहकारः व्यापिनी। तो एवं द्वादश स्वराणां षण्ढवर्याणाम् अत्र द्वादश चक्रेषु समन्वयः क्रियते इति एका पद्धतिः। कुत्रचित् कस्मिंश्चित् अन्यत्र कस्मिंश्चित् ग्रन्थे प्रणव अवयवभूता अक्षरत्रयं गृहीत्वा अकारः, उकारः, मकारः इति व्यावृत्य यत्किमपि कंठतालु और स्थान प्रयत्नादि संयोगेन उच्चारयितुं शक्यते तत्सर्वं तद्व्यावृत्य अर्धमात्रा सिता नित्या या अनुच्चार्या विशेषता। तो अनुच्चार्य अंशमात्रं गृहीत्वा पादत्रयान् तत्र मात्रात्रयाणां त्रिमात्रं व्यावृत्य किं भवति बिन्दु अर्धरोधिनी नादनादान्त शक्तिव्यापिनी समना उन्मना इति द्वादशवर्णा चक्रद्वादशपदेन गृह्यते इति द्वितीयः पर्यायः। तृतीय कस्मिंश्चित् पद्धत्यां मूल स्वाधिष्ठान मणिपुर ये साधारणतया यत् काश्मीर बहिर्भूतेषु तंत्रेषु तु एवमेव भाव्यते। तत्र मूलाधार स्वाधिष्ठान मणिपुर अनाहत विशुद्धि आज्ञा भ्रूमध्य इति षट्चक्रेषु और ततः षट्चक्राणाम् उपरि बिन्दुकला निरोधिका अर्धेन्दुनाद नादान्त उन्मनी विष्णुवक्र ध्रुवमंडल शिव इति षोडशाधार चक्राणि परिकल्प्यन्ते। षोडशार पक्षे यह शिवः ससहस्रार चक्रनाम्ना ब्रह्मरन्ध्रनामा वा आकार्यते। तो एतेषां मते ब्रह्मरन्ध्रम् और तत्र शिववक्त्रम् और भैरवविलम् इति एषु भेदः नास्ति। शिवात् ऊर्ध्वे परमशिवस्थानं यत्र शिवशक्तियुगलं युगलब्धभावेन सामरस्यापन्नं विराजते तत्स्थानं परकन्ननाम्ना स्मर्यते। यत्र चन्द्रमसः षोडशकलाः नित्योदिताः शुद्धप्रकाशादात्र्यो विलसन्ति। अस्मिन् पद्धत्या तृतीयायां षण्ढानां व्यावर्तनं नास्ति। ऋरि लृरि इति आहत्य षोडशस्वराणाम् एवं विधा योजना क्रियते। तच्चक्रस्थं शिवम् अर्थात् परमशिवहंस नाम्ना द्वादशकलात्मक सूर्य नाम्ना वा संस्मरन्ति साधकजनाः। केचन तमेव देवं परमहंस नाम्नापि भावनातिरेकेण वदन्ति।
हंसः न बाह्यहंसः सूर्यः न भवति, अतएव तमेव द्वादशान्ते यः षोडशात्मना द्वादशकलात्मकसूर्यात्मना यः योगिनाम् अन्तःकरणे स्मरति, अन्तःकरणस्य तत्र हृदय अनाहतस्य द्वादशदलात्मकं यत् सूर्यः तस्यैव नाम परमहंस भवति। हंसपदस्थितः हसवर्णयोः पुरुषप्रकृतिरूपकं हकारः प्रकृतिः सकारः जीवः इत्यनयोः सामरस्यं जगच्चरात्मकम् एभ्यः एव समामनन्ति भावुकाः इति कस्मिंश्चित् पद्धतिविशेषे अत्र पञ्च षडाधिका पद्धतयः उपायान्तरेण सङ्गृहीताः सन्ति। तो अत्र स्वातन्त्र्येण यतोहि न भवति, तो अतएव यस्य गुरुक्रमात् येन यादृशा पद्धतिः सम्प्राप्ता तामेव अनुसृत्य ये प्रवर्त्यते। भक्तिः यावत्तु तत्तु केवलं लिखितम् एव। वाहच्छेद आद्यन्त विकल्पक्षय वाहच्छेदः आद्यन्तकोटिनिभालनम् आद्यन्तकोटिनिभालनादय योपाय। तत्र आद्यन्तकोटिनिभालनं तत्र हठपूर्वकं न भवति, तस्य कृते भगवत्याः आराधना अपेक्षते। मां मज्जयस्व तव चित्पदे मां मज्जयस्व इति कालिदासः भगवतीम् अभ्यर्थयति। श्रीतत्त्वचिन्तामणि धृतषट्चक्रनिरूपणे अत्र षट्चक्रनिरूपणम् एकस्तु वर्तते कः पुण्यानन्दनाथप्रणीतं पुण्यानन्दगिरिप्रणीतं षट्चक्रनिरूपणं तस्माभिः अधीतम् अस्मिन् कक्षायां। किन्तु षट्चक्रनिरूपणं तत्त्वचिन्तामणि इति अस्य कश्चित् व्याख्या वा भविष्यति अथवा कश्चित् स्वतन्त्रः ग्रन्थः प्रतीयते। शिवस्थानं शैवा परमपुरुषं वैष्णवगणा लपन्तीति प्रायो हरिहरपदं केचिदपरे परं देव्या देवी चरणयुगलाम्भोजरसिका मुनीन्द्रावप्यन्ये प्रकृतिपुरुषस्थानममलम्। ये प्रकृतिपुरुषस्थानं प्रकृतिपुरुषयोः यामलात्मकं स्थानं, तत्र पुरुषः प्रकृत्यां मायादि और प्रकृत्यन्तानां तत्त्वानां समावेशः प्रकृतिपदेन, पुरुषदिपदेन शुद्धविद्यामारभ्य शिवपर्यन्तानां समावेशः भवति। तर्हि एव भवति प्रकृतिपुरुषस्थानम् अमलम् अन्ये मुनीन्द्राः कल्पन्ते भावयन्ति। गुरुपादुका ध्यानप्रसङ्गेऽपि द्वादशवर्णात्मकं चक्रं स्मर्यते। विश्वघस्मरमहच्चिदोत्कटं व्यामृषामि युगमादिहंसयो आदिहंसयोः यः सहस्रारचक्रे द्वादशवर्णात्मकं चक्रं स्मर्यते। तत्र द्वादशवर्णाः मन्ये यत्र गुरुपादिकास्मरणे हकारः सकारः स षकारः मकारः लकारः वकारः यकारः वकारः रकारः यकारः ओंकारः इति नववर्णा द्वादशवर्णाः द्वादशान्तसरसीरुहोदरे व्यामृषा द्वादशान्तसरसीरुहोदरे द्वादशकमलदलम् एक अनाहतचक्रं भवति, सहस्रारेऽपि भवति। गुरुपादुकास्मरणमन्त्रे अस्य द्वादशदलस्य सहस्रारचक्रे ध्यानं क्रियते। तो ऊर्ध्वं बिन्द्वादिवर्णाः एतेषां बिन्दुचन्द्ररोधिनीनां मध्ये मध्ये तत्तद्वयान्तरे शून्यस्थानं प्रकल्प्य बिन्दोर उपरि अर्धचन्द्र बिन्दोरुपरि अर्धचन्द्रः अर्धचन्द्रोपरि रोधिनी रोधिन्याः उपरि नादः नादस्य उपरि नादान्तः। एवं नादान्त और बिन्दु अर्धचन्द्रयोर्मध्ये शून्यस्थानं, तदनन्तरं रोधिनी नादित्यनयोर्मध्ये अपरं शून्यस्थानम्, एवं परिकल्प्य पञ्चशून्यस्थानानि कल्प्यन्ते। और भङ्ग्या पञ्चशून्यानि शून्यपञ्चकं भवति। तत्र विज्ञानभैरवरीत्या तु मूले हृदये पृष्ठे और तत्र पञ्चशून्यानि भवन्ति। शिरसि मूर्धनि हृदये पृष्ठे मूले पञ्चशून्यानि भवन्ति। और अन्यत्र पञ्चशून्यानि भवन्ति
बिंदु त्रिकोण अष्टार दशारद्वय और चतुर्दशारम् आहत्य यतो हि अत्र रूपादिकल्पना न भवति केषाञ्चित् नादात्मना एव भगवत्याविर्भावः भवति अतएव एतान् आहत्य नावहौ पञ्च जपकाले यत् पञ्चशून्यं विभावयेत् तत्र शून्यषट्कं या शून्यपञ्चकं पञ्चावस्था शून्यषट्कम् और किं भवति सप्तविशुवं षोडा ऐक्यं विभावयन् मनोरर्थान् संस्मरन् मन्त्रजपः क्रियते। तो तद्वद् अत्र पञ्चशून्यस्थानानि पञ्चशून्यानि बिन्दु अर्धबिन्दोः पूर्वं शून्यम् अर्धचन्द्र बिन्दु अर्धचन्द्रयोरन्तराले एक प्रथमं शून्यं द्वितीयम् अर्धचन्द्र रोधिन्याः मध्ये द्वितीयं शून्यम् और तस्य उपरि अग्रे चतुर्थं शून्यम्। तो एवं तत्तद्यान्तरे शून्यस्थानं प्रकल्प्य पञ्चस्थानानि परिकल्पन्ते एतानि शून्यस्थानानि विगततया आकाशपदवाच्यानि भवेयुः इति सम्भाव्यते। तो पञ्चशून्यानि एव पञ्चव्योमाम्बा इति नामधेयः। पञ्चव्योमा भवति तत्र स्थूलाकाशः सूक्ष्माकाशः चित्ताकाशः चिदाकाशः और अन्यत् भवति परमाकाशः। एवं परमाकाश एव पंचशून्यात्मत्वेन भाव्यते। तो ये प्रक्रिया बहु स्थूलं वर्तते बहु सूक्ष्मं वर्तते। विज्ञानभैरवस्य उपाये तु हृदये पृष्ठे मूले और मूर्धनि पंचशून्यानि विभावयेत्। और श्री विद्यापक्षे जपकाले जपांगत्वेन शून्यषट्कम् इति लिखितम्। पंचावस्था शून्यषट्कं सप्तविशवं षोडा षड्विधम् ऐक्यं मनोरथांश्च भावयन् जपं कुर्यात्। यद्यपि प्राणादयः कार्यपरतया कार्योपयोगितया च तत्तत्कार्यनिर्वाहाय समस्ते शरीरे गदागदक्रमं भजमाना विभिन्नदेशावस्थिता स्वस्वनिर्दिष्टकार्याणि विदधति तथा विवाहतया तेषां समवायो हृद्देशे अङ्गीक्रियत इति क्रमः। प्रवाहच्छेद इति उपायं ये उपायम् आसादयन्ति तेभ्यः वाहच्छेद इति उपाये किं नाम वाह इति आदौ ज्ञातव्यम्। तत्र वाह इति पदेन किं विपरीतम् अस्यैव विस्तरः अनेन व्याख्यात्रेण क्रियते। विनियमक्रमेण स्थानान्तरितं कृत्वा दुर्गं तम् अवसार्य झटित्येव सौरभं प्रसारयति सोऽपि पावकपदेन स्मर्यते। पावकं पावकसंज्ञा भवति पवित्रकरणतया पू ये पावनार्थं भवति पूयित्र पवित्रं। ततः क्रमश उत्थिता शक्तिर्हृदयाश्रिता सती द्वादशान्त ये दुर्गन्धम् अवसार्यस्य भवति चन्दनलेपे चन्दन न्यायेन ये जलादि संपर्केण चन्दने पूतिः दुर्गन्धिः समायाति तस्य घर्षणेन तेनैव सुरभिना दुर्गन्धी अभिभूयते अवसार्यते। अतएव यह ये भाष्ये भगवता शंकराचार्य महाभागेन क्वचित् लिखितम् भगवता भाष्यकारेण अत ऊर्ध्वं जगदातीतं वर्तम योगिजनगम्यं लभ्यं वा अचिरात् अनुश्रीयते। वाह पंच प्राणादि पंचवायवः। वाहादया तत्प्रधनं चेति वाह तत्प्रधने तयोः प्राक्शक्तिप्राणे परिणता इत्यानीत्या शक्तिः प्रथमाविर्भावयो अवरोहक्रमे प्राणा एव इति तन्त्रागमशास्त्राभियुक्तः। वाह शक्तेः साकाशात् स्वरूपं लभ्यते अतः संवित् शक्तिरेव तत्प्रधनस्थानम्। अर्थात प्राण वाह भवति प्राणस्य वाह प्राणस्य संचारः और संवित् शक्तिः भवति प्रथनम्। तत्र निषेधुषी सुखम उपविष्टाः यद् सुखम उपवेष्टुम् इच्छुः त्वं निखिलं जगदपि तव धामनि चित्तः पदे प्रकाश विच्छुरित विस्मरशाख्ये स्वे महिमिनि मां मज्जयस्व शुद्धं कारय। यदि मज्जनादिभिः शुद्धं भवति तथैव मां शोधय। देहेन्द्रे तदेव माता बालकं मरवकं स्नपयति स्नानादिभिः शोधयति एवं मां मज्जयस्व। विनिवर्ज्य शुद्धात्मचित्प्रकाशे समुन्नीय स्वाभिन्नतया क्रूरे संस्थाप्य विशुद्धात्मभावनया जीवनाय प्रबोधय। टुमज्जो शुद्धौ इति तुदादिगणे
तुदादिगणे पठितो धातुः परस्मैपदे प्रयुज्यमानो अपि अत्र आत्मनेपदे प्रयुक्तः तत्र कवयो बहुलं प्रयुञ्जन्ते इति नीत्या समाधेयम्। किं काव्येपि काव्येपि बाहुलकाः भवन्ति। निरङ्कुता कवयः इति काचित् उक्तिः सम्पदः, परन्तु काव्ये सामान्य प्रवृत्तिः इत्यादि हाँ वो औरादिषु भवति सम्पदः, परन्तु काव्ये तथा अधिकारः नास्ति। किञ्च वैदिकप्रयोगे पदभेदेन प्रयुक्ताः क्रियाप्रयोगा वा छन्दोवत् सूत्राणि भवन्ति इति आदिमान्यतया सह्या गण्यन्ते तत्रैव अत्रापि दोहरणीयम्। महाकविप्रयोगदर्शनम् अपि क्वचित् प्रमाणीक्रियते। महाकविप्रयोगदर्शनात् यतो हि महाकविना आत्मनेपद टुमजस्क धातुः आत्मने तुदादिगणे टुमजस्क धातुः परस्मैपदे आत्मनेपदे परस्मैपद धातुः आत्मनेपदे प्रयुक्तः तत्र कवयो बहुलं प्रयुञ्जते इति नीत्या पुरापि एकद्विवारम् अस्य प्रसङ्गः आगतः। भूयान् घस्मरी घस्मरः घस्मरी इति पदेपि तत्र ङीष् यद्वा स्त्रीप्रत्ययः तत्र न भवति। घस्मरा इति स्थाने घस्मरी इति स्यात् इदानीं न स्फुरति। अस्माभिः अधीतम् अस्मिन्नेव काव्ये अधीतं। भूयान् खलु शब्दस्य प्रयोगविषयः इति पाताञ्जलोक्त्या सर्वं कृत्स्नतया अज्ञात्वा परस्मैपदम् एव इति आग्रहो दुराग्रहपदम् एव अंचेद इति केचित्। प्रणवस्य अक्षरत्रयपदे यस्य बहु आग्रहः विस्तरः मां मज्जयस्व इत्यस्य बहु आकरः तत्र लिखितं। यद्यपि तत्र एकवारं मां मज्जयस्व यदि तत्र स्थानादीनाम् अज्ञानपूर्वकं भगवती कयाचित् अनुग्रहेण साधकं तत्र स्वस्वरूपे यद्वा द्वादशान्ते नीत्वा तत्र स्वस्वरूपे स्वचिदात्मने पदे कस्मैचित् भक्तं स्थापयेत् चेत् ततः स्वातन्त्र्येण तस्य आरोहावरोहे बाधा भविष्यति। अत एव तस्य स्थानादिकं सम्यक् ज्ञात्वा तदनन्तरं भवति भगवत्याः अनुग्रहपात्रता। एवं स्थानादिविषये व्युत्पन्नः वाह और प्रथा विषये व्युत्पन्नः साधक एव भगवत्याः द्वादशान्ते यत्र प्रपञ्चातीत यत्र प्रपञ्चः प्रपञ्चस्य लयः भवति लीयते सचराचरं तस्मिन् पदे स्थापयितुं शक्यते। प्रणवायवाक्षरत्रयं जागृतस्वप्नसुषुप्ति पदेन अपि अभिविधीयते। सुषुप्ते स्थानं भ्रूमध्यं स्थितो बिन्दुरिति रिल्लेखः अपरपर्यायः। चैतन्याभिव्यक्ति हेतुर्नादस्तुरीयः अर्धचंद्ररोदिनीनादात्मकीर्तिकी तुरीय भावना आस्ते। तुरीय परमानंदरूप अस्य जागृतादि अवस्थात्रय यद्वा अवस्था पंचको अर्थः वह विचारयिष्यामः। ओम नमो अहं पदार्थाय लोकानां सिद्धिहेतवे सच्चिदानन्दरूपाय शिवाय परमात्मने ओम नमः शिवाय सततं पंचकृत्य विधायिने चिदानंद घनस्वात्मा परमार्था अस्याग्रिमं स्तोत्रं एनम् एकवारं पठ्यताम्। ये निरावरणयुक्तशालिनः ये निरावरणयुक्तशालिनः तान् प्रतिस्फुरति तत्परं नभः तान् प्रतिस्फुरति तत्परं नभः यत्र मे यमिति मातृघस्मरे यत्र मे यमिति मातृघस्मरे वासनापि न जगद्विभेदगा वासनापि न जगद्विवेदगा। वासनायाः सति अपि तत्र मात्र मान मेयानां त्रितयानां युगपत्यत्र अलङ्ग्रासः भवति तत्र वासनायाः सति अपि प्ररोहाय न भवति। तदुक्तं प्रतिविज्ञानहृदये बीजावस्थापन प्रविलापनतस्तानि। बीजावस्थापने पुनः प्ररोहः भवति वासनानुरूपं, प्रविलापने तस्य प्ररोहः अपि न भवति। अर्थात योगी स्व विश्रांतिं प्राप्नोति, विश्रांतिपदं भजते।
ओम नमः शिवाय सततम पंचकृत्य विधायिने चिदानंद घनस्वात्मा परमार्थापवास हनुमंते स्वामी ओम नमो नारायण.